वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। मैं आज श्री गणेश अथर्वशीष पाठ करके आपको सुना रही हूँ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खलिदं ब्रह्मासि तं साक्षादात्मासि नित्यं नित्यं वस्मि सत्यं वस्मि अवतमम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवनुजा भवशिष्यम् अवपश्चातातम् अवपुरस्तातम् अवोत्तरास्तातम् अवदक्षिणास्तातम् अवचोधास्तातम् अवधरास्तातम् सर्वतो मां पाहि पाहि समं तातम् तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्ममय तं सच्चिदानन्द द्वितीयसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमय विज्ञानमयसि सर्वं जगदिदं तयो जायते सर्वं जगदिदं तयस्तिष्ठति सर्वं जगदिदं तयि लभ्येति सर्वं जगदिदं तयि प्रत्येति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहोत्रयातीतः तं कालत्रयातीतः तं मूलाधारसितोऽसि नित्यं तं शक्तित्रयात्मक तं योगिना ध्यायन्ते नित्यं तं ब्रह्मास्तं विष्णुरु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमासस्तं ब्रह्म भूर्भुवस्सुरः वर्णादि पूर्वमुच्चार वर्णादि तदनन्तरः अनुस्वार परतरः अर्धेनोद्लसितं तारेणोरिद्धम् एतत्तं मनुष्यरूपं गकार पूर्वरूपम् अकार मध्यम रूपम् अनुस्वार शांत रूपम बिंदुनरुद्ध रूपम नाद संधान सहिता संधि शैषा गणेश विद्या गणकरीषि निश्चित गायत्री छंदः गणपति देवता ओं गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशशङ्कुशधरिणं रत्नं च वरः हस्ते बिभ्राणभूषकध्वजनं रक्तलम्बोदरं सुपकर्णकं रक्तवाससं रक्तानुगन्धिकं रक्तपुष्पे सुपूजितं भक्तानुकंपितं देवं जगत्कारकम् अच्युतम् आविर्भूतं च शिष्टायुत प्रकृते पुरुषात्मकम् एवं ध्यायन्ति यो नित्यशय योगी योगिनावरः नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम गं गजानन गणपतये नमः। श्री गणपति अथर्वशीष समाप्त।